सर्वलोकैकजननी सर्वाभीष्टफलप्रदे रक्ष मां क्षुद्रजालेभ्यः पातकेभ्यश्च सर्वदा जगत्तिदे जगन्नेत्रे जगन्मातर्जगन्मये जगद्दुरितजालेभ्यो रक्ष मामहितहरा वाङ्मयं कायकरणैर्जन्मान्तरशतार्जितं पापं नाशय देवेशि पाहि मां कृपया निशं जन्मान्तरसहस्रेषु यत्कृतं दुष्कृतं मया तन्निवारय मां पाहि शरण्ये भक्तिवत्सले मया कृतान्यशेषानि मदीयैश्च कृतानि च पापानि नाशयस्वाद्या पाहि मां वरदेवते ज्ञानाज्ञानकृतैः पापैः सम्प्राप्तदुरितं क्षणात् निवारय जगन्माता रभिलैर्निवारितम् असत्कार्यनिवृत्तिं च सत्कार्यस्य प्रवर्तनं देवतात्मानुसन्धानं देहि मे परमेश्वरी सर्वावरणविद्यानां सन्धासेनानुचिन्तनं देशिकाङ्ग्रस्मृतिं चैव देहि मे जगदीश्वरी अनुसूतपरब्रह्मानन्दामृत निषेवणम् अत्यन्तनिश्चलश्चित्तं देहि मे परमेश्वरी सदाशिवैद्यैर्ध्यान्तरैः देवताखिर्मुनीश्वरैः उपासितं पदं यत्ता देहि मे परमेश्वरी इन्द्रादिभिरशेषैश्च देवैरसुरराक्षसैः कृतं विघ्नं निवार्यासु कृपया रक्ष रक्ष माम् आत्मानमात्मनः स्निग्धमाश्रितं परचारकं द्रव्यदं बन्धुवर्गं च देवेशि परिरक्षणः उपासकस्य यो यो मे यथाशक्त्यानुकूलकृत् सुहृदं रक्षतं नित्यं दुष्यन्तमनुकूलया दैहिकान्नाना हेतुकात् केवलाद्भयात् पाहि मां प्रणतापत्ति भञ्जसे विश्वलोचसे नित्यानन्दमयं सौख्यं निर्मलं निरूपाधिकं देहि मे निश्चलां भक्तिं निखिलाभीष्टसिद्धिदे यन्मया सकलोपायैः करुणीयमितः परं तत्सर्वं बोधयस्वाम्ब सर्वलोकहिते रते प्रदेहि बुद्धियोगं तं येन त्वां पयाम्यहं कामानां हृद्यसंरोहं देहि मे कृपयेश्वरी भवाब्दौ पतितं भीता मनाथं दीनमानसम् उद्धृतकृपया देवी निदेहि चरणाम्बुजे इति बालरक्षास्तोत्रं सम्पूर्णम्।